श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीलक्ष्मी हयवदन मंत्रमाला मालिका स्तुतिः। ओमित्यात्मानमन्तर्नियमितकरणैर्ध्यायतां ध्यायतीहाम्। ओमित्येव स्वयं यः परिह्यत विहतिं सिद्धिमादातु कामः। वक्त्रेवाहस्य तस्य स्तुतिमतिमितवाक्प्रस्तुवे तन्मनोद्यद्वर्णाद्य विधावद्य दाराभिरध्य ऋग्भिः शासस्यमानो महिमजुषि यजुष्येष जोगुष्यमानः साम्नातोष्टूयमानो मुनिजनहृदयाब्जेषु राराज्यमानः निहारोर्विधराभा प्रतिभटरुचिभिः किञ्च भाभास्यमानः श्रेयहस्तेयो विदता मम हयवदनाभिख्यायमानः यच्चत्वच्चाच्च बोध प्रसरमिह स नश्चन्दमात्रा प्रकल्पा चिच्चित्र प्रपञ्चस्थिति गति नियति मूग्नि तुङ्गस्तुरङ्गः भङ्गव्यासङ्गदूर प्रसृमरशरदूद्भूतराकासुदांशु योत्स्रा सच्चाय विद्या विसरित वितरण स्थूललक्षोपलक्षः जुष्टो देव्या तया व्यान्निगम समुदय द्रोह संरम्भ गर्ज हैते यारण्यवाह द्विषदुदित रवण्य चिकीर्षान्युकुलस्य वक्त्रेवाहस्य हेषा हलहल निनदेर्भूतपूर्वे प्रवृत्ते भ्रान्तत्वोरस्तोर्वतीर्य नृततर ममुमाश्लिष्य या विस्मितास्ते सारहसाम्नामुदारः सरसतर रुचामुद्विरन्तर्दिदूरा भद्रावष्टभ्यष्टर्विधिनिधि यजुषां भाग्यमातर्वनानाम् अङ्गानां तुङ्गशृङ्गं लगतु मम तुरङ्गोत्तमाङ्गोऽन्तरङ्गे सद्यो हद्यानि पद्यान्यपि परिकलयन् विश्वविद्यानिषद्या मध्ये बिम्बं सुधां शोर्द्रुमणि निभमणि श्रेणि बाराजिराजत् हारैस्तारैरुदारैरपहसित सुधासागरोत्सारि पूरैः वामाङ्कावासलीला कुतूकललितया प्याङ्कितः पङ्कजाक्षा शङ्खातङ्कं च पङ्कं तिरयतु करुणा पङ्किलः कश्चिदर्वा रूढा प्रौढासु वाचा स्वपि पुरुषमतिव्या पृथिव्याप्य षोडा स्वादूतान्तासु तासु प्रतिहतगतिता त्वन्नु तावनेर्वन् इत्थं सत्यप्यहं यत्तव गुणगणनारम्भ संरम्भनिघ्नः स्थाने तत् येन बालोऽप्यति विततभुजो विसृतं भक्तिसिन्धोः पातालभूम्यम्बरतलनिलया वास जायास सारात् यातायातानुपूर्व्या दविगतजननी गर्भविभ्रान्तियोगात् वेद्या वेदावशर्मास्खलितगतियतीशान राज्यासभाज्यः शान्ता शान्तं समृद्धिं वितरतु सममम व्याजवाजी विराजी यस्मिन् विज्ञानवार्धावधि जगति पुरोजृम्भमानेष्टमूर्तेः मूर्तिः सा दक्षिणाख्या त्रिदश परिषदा बिन्दुरालक्ष्य दक्षा वाणी सा पद्मसद्मप्रियत मृगमगृहिणी काप्यबाणीह वेणी पाराशर्य प्रधानोऽप्यगणि मुनिगणः पल्वलं पातु सोर्वा वेदोद्वारोद्यतं तत्प्रदिशतु मिथुनं शर्म शर्वादिमानं सेवा हेवक भूमोद्य दहमः मिकाकुञ्चन द्वेषि मूर्धां शीर्षेष्वाभान्ति यस्य द्विगुणमणिलता भावभाजः कटाक्षाः कल्योत्फुल्लाम्बुजात प्रमदबर निराकार निस्तन्द्र दृष्टेः दाक्ष्यं लक्ष्येतः धातुः क्व न खलु जगति जालनिर्माणलीला रम्भे संज्ञा विद्यावप्यत च तदुचितानेकमूर्तिप्रक्लपौ तत्तत्कृत्य प्रपञ्चेष्वपि च दिविशदां दैत्यपाशाह्यतानाम् आम्नायानां दयाद्रो यदि हयवदनो नो धृतिं संविदद्यात् हस्तालम्बाय भूयात् समम पतिसतां स्रस्तवृत्तस्य नित्यं न्यस्ताशेषागमाद् धेरधिकमपि समं वस्तुनि यस्य न स्ततः
शस्तामस्तोकदी संस्तुतिमपि जनयन् यो नयन्मोहमस्तं न्यस्तं यः सव्यहस्ते कलयति स च मुदा पुस्तकं मस्तकेर्वा रत्नं यत्त प्रत्नवाचा निरुपम सुषमाकान्तसीमन्तिनीनां सीमन्ते नित्यलाल्यं हृदयसरसिजे जस्रदार्यं बुधानां दुग्धोदन्वत्तनूजाकर जयुगलीलालनोद्यन्मृजातो नित्यं नूत्रं ह्ययास्य मम कलयतु तन्निसपत्रं प्रयत्रं नत्वं यद्भिन्नवृत्तावघटितु मुपलभ्योऽद्य मादृग्विरेमुः ते ते नारायणाख्यामितर विबुध साधारणीं कर्तुकामाः यस्मिंस्तयोगरूढयोर्गुणमणिजलदौ पुष्कलं वर्तनं स्यात् देवो मायादवोऽसौ दयतु ह्यधि रुजां सैन्धवो बान्धवो नः कर्णावर्णोज राजा राजन्मुकुलदलसमावर्तो तो नर्वणो मे प्रोनूर्यास्तां ललाटे कुटिलविधि समुत्कीर्ण संकीर्णवर्णान् वर्ण्यते यावमुष्य त्रिभुवन वपुषे व्योमपातालरूपौ पर्णैवाप्यर्नसा वा सततमपि रुचिं पूर्णयद्भिर्महद्भिः मण्डल्या मण्डनानां मणिगणगृणिभिर्गूर्णितद्योमनीनां नीरन्ध्रं मण्डिताङ्गं सितकररुचिरे पुण्डरीके निषन्नः आम्नायानां शिखण्डैरवगत गरिमाखण्डिता खण्डलारिः दण्डं पाषाण्डषण्डे चिपसु स तरसा वाजितुण्डप्रकाण्डः एकोग्रे लोकमात्रा सहमहित विह्यन्तु मानस्तमुन्देयो नाभिपद्मे विधातुर्जनिमपि कलयन् यो नयत्यागमांस्तं लोकान्मायैकमूलाक्षर रुचिरकला मातृका सा यदीया सोऽसाविष्टं प्रकृष्टं घटयतु दितिजस्फोटको घोटको नः प्राण्यायेनाध्वराणां मनुमय तनुमादाय विश्वन् विनिर्यत् ज्वाला माला जटालानलहतु ह्यविषां सारमास्वद्य चारुं गीर्वाणान् वारवाणान् नियमितकरणं सूर्तमाप्याव्यकामः कल्प्यन्ते याजमानाः कलयतु समुद्रं कोऽप्यनर्वा न नेर्वा अव्यादव्याहतार्थो धियमुपजन यन्नव्ययो व्याजवाची भव्या कृताद्या कृतिमतनुतयो नामरूपद्वयस्य योऽन्तर्यन्तुं च मन्तुं युधसितुमधिषज्जन्तु जातस्य यो वा कल्पान्तोल्पान्यलोकग्रसन समुदितापीन तानदितुन्दः ओदन्वन्मेखलन्ता ध्वलिनिलययुतात् स्मातलादा च लोकात् नालिका वासादवहितमनसा पीठिते स्थासृजाते याग्लालक्षि कश्चित् सकृदपि नमतां साध्वसन्ध्वंसदक्षः भक्तानुक्रोशलक्ष्मा चपयतु मम ह्यच्छोभमच्नासवाजी गीते दैतेयमोहं कुलयितु मनसो यस्य हेषानुशक्ते प्रख्यातोर्गीतभक्तिं श्रितवती जनिते रोदके द्राक् देवाः सम्भ्रान्तभावा दितिजकुलमलं व्याकुलं दूतगर्वा गन्धर्वा मोहशेषं समजनि जगति शेषमेषोऽवतान्मां तं किं शब्दस्य मूर्ध्नि क्वचिदुदितमुपश्रुत्य यत्तत्प्रदादि वप्येतद्योजयित्वा कटुरटन पट्टुस्वैरवाचोऽपि जन्तोः सद्यः सिद्ध्यन्ति वान्यो नमदमरशिरसद्य यत्पादपद्म ध्यानाद्राक्षासदृक्षाः कलितगुरुशिरः कम्पनाः पातु सोर्वा वक्तुं सूक्तुं सुधाक्तं प्रतिकतकवचो वीचिवेगं च हर्तुं कर्तुं काव्यं च भव्यं हितमपि पुरुषार्थं च तत्त्वं च वेत्तुं वाञ्छा चेन्मानसाञ्चं स्फटिकमणिमयक्ष्माधरा बादरीकृत् रोचिर्वीचिभिरारादखिलमपि जगत् लाभयन्तं हयं तं
पुष्णान् हर्षं सुराणां जनिमयमयति स्मेति नो वक्तुमीशे प्रागेवासीत् प्रमत्तासुरगृहनिकरे यत्सुराणां प्रहर्षः श्रुत्वा विर्भूतिहेतुः श्रवणसमुदयानान्तरे न युक्तः तस्मादस्मात् तन्यान् ध्रुवमतितुम् सावभिरासाश्वभासा एतश्वेतोऽपि राजद्रजत गिरिवराकाराधिकारी विद्युद्योतिभासोद्य दरुणकिरणोन्निद्रपद्मं वहन्त्या कालिन्दी मन्दिरेन्दी वररुचिरापाङ्गधाराभिरारात् सिञ्चत्याङ्गनि देव्या सततकृत परिष्वङ्गतो व्यातुरङ्गः मञ्जीरं मञ्जुलं ते हयमुख मामा सञ्जीवनायास्तु सिञ्चा व्याजेनाय वाचा मनितरपरतां व्यञ्जयत्वत् पदोर्यत् लग्रं तद्वारणासु द्विगुणमुनिजनस्तो महत् पद्मनित्यो लासाया सादितात्माद्वयमिव सविदे जाग्रदर्कस्य बिम्बं हारिद्रं किन्नुं सूत्रं श्रुतितति सुदती कण्ठभूषार्थक्लुप्तं स्रोतसारस्वतं वाग्मयजनन गिरे निःसृतं वेति शक्यं वक्त्रे वाहस्य वामप्रसूतितललसद्वयमसत्पुस्तकान्तः दिव्यात् सूत्रं पवित्रं मम कलयतु शं भानुभानोः सगोत्रम् श्वभ्रे ब्रियातीन्दी तीतनुजनुषो भ्रामयित्वा विबिन्दन् शीर्णाङ्गान् कीर्णकेशान् वृषमतिरभसं पातयन् निर्जराणां स्वाराज्यं प्राजयन्त्यो मिहिर इव हिमज्याधरादुच्चिहानः बाबात्यश्वास्य वामेतरकरविधृतश्च कराजस नोव्यात् शिष्याणां चित्तभूमौ प्रचुरतरतमः कण्टकानि व्यपोह्य शिक्षात्यर्थं कटाक्षामृत सविसरै शास्त्रीयबीजानि वक्तुं निर्निद्रो ज्ञानमुद्रा रुचिरकरतले दक्षिणे योक्षमालां बिभ्रान्त्यश्रवक्तः सहरतु नितरामहंसां संहतिं मे रम्यं स्यादिम्बमिन्दोः शरदुदितरुचेरम्बरान्निर्देतेत् किं वा डिण्डीरखण्डं कलशजलनिधेः किं नु वा पुण्डरीकं वाग्ब्रह्मोद्यामलीला गृहमिति विबुधैरुह्यमानो हयास्ये नोपातः सव्यहस्ते मम भवतु शुभालम्बनं कम्बुराजः सेव्या शर्वादिसर्वत्रिदश परिषदा शश्वदासाश्विनी श्रीः अस्माकं या सपत्नी लसति बत शिरोस्यादिरूढेति शेर्ष्यं जेतुं ता सन्ततोदित्वरवरमहसा भाति नक्षत्रमाला देवच्छन्दे स्थितां यं सततमपि समाराधयन्तीव सोऽव्यात् नन्तुः सन्त्रासहारी दददपि हरितां शश्वदात्मन्यनूनां यस्तां मूर्त्येव नित्यं प्रकटयति हरेः पुरुषस्यापि सत्यं श्रौतीं मुख्येतरत् वावगतिमपि विशिष्टाद्वितीयत्वदृष्टिं स्पष्टीकर्तुं जगत्यां स्फुटयतु स जटि स्मदिष्टं विशिष्टं मस्तेर्वन् विस्तरैः किं विहर मम मनो मन्दुरायाममन्दं कल्पन्ते नुप्लवास्ते मम सततमिमे हीन्द्रियाश्वादशापि किं चात्रानल्पकल्पा वसरविसरदुच्छाव चाकारमूर्तिर् स्फूर्तिस्फीतोरुकर्म प्रणुत तृणगणशर्वणाय प्रणीतः वस्तूरीकर्तुमर्चा विदिषु समुचितं नान्यदस्येति जानन् कस्तूरीरङ्गनाथः स्तवमिममुपदामादिमाश्वस्य दत्ते यस्तु नो योतिरिक्तः सकलमपि च तं ह्यद्यन्नर्थमस्मिन् स्वस्तूलीकारधीरां वितरतु पठतां वागधीशः स बुद्धिं श्रीलक्ष्मी हयवदन मन्त्रमालिका स्तुतिः समाप्ता।